आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेषजगदाधारं लक्ष्मीनारायणं भजे। अपार करुणाम्भोधिम् आपद्बान्धवमच्युतम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे। भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे। सुहदं सर्वभूतानां सर्वलक्षणसम्मुचम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे। चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे। शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे। पीताम्बरं धरं विष्णुं विलसत्सूत्रशोभितम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे। हस्तेन दक्षिणेन यज्ञ अभयप्रदमक्षरम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे। य पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकं विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेषजगदाधारं लक्ष्मीनारायणं भजे। अपार करुणाम्भोधिम् आपद्बान्धवमच्युतम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे। भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे। सुहदं सर्वभूतानां सर्वलक्षणसम्मुचम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे। चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे। शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे। पीताम्बरं धरं विष्णुं विलसत्सूत्रशोभितम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे। हस्तेन दक्षिणेन यज्ञ अभयप्रदमक्षरम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे। य पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकं विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेषजगदाधारं लक्ष्मीनारायणं भजे। अपार करुणाम्भोधिम् आपद्बान्धवमच्युतम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे। भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे। सुहदं सर्वभूतानां सर्वलक्षणसम्मुचम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे। चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे। शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे। पीताम्बरं धरं विष्णुं विलसत्सूत्रशोभितम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे। हस्तेन दक्षिणेन यज्ञ अभयप्रदमक्षरम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे। य पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकं विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। आर्तानां दुःखशमने
दीक्षितं प्रभुमव्ययम् अशेषजगदाधारं लक्ष्मीनारायणं भजे अपारकरुणाम्भोधिम् आपद्बान्धवमच्युतम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे सुहदं सर्वभूतानां सर्वलक्षणसम्मुचम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे पीताम्बरं धरं विष्णुं विलसत्सूत्रशोभितम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे हस्तेन दक्षिणेन यज्ञ अभयप्रदमक्षरम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे य पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकं विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेषजगदाधारं लक्ष्मीनारायणं भजे अपारकरुणाम्भोधिम् आपद्बान्धवमच्युतम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे सुहदं सर्वभूतानां सर्वलक्षणसम्मुचम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे पीताम्बरं धरं विष्णुं विलसत्सूत्रशोभितम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे हस्तेन दक्षिणेन यज्ञ अभयप्रदमक्षरम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे य पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकं विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेषजगदाधारं लक्ष्मीनारायणं भजे अपारकरुणाम्भोधिम् आपद्बान्धवमच्युतम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे सुहदं सर्वभूतानां सर्वलक्षणसम्मुचम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे पीताम्बरं धरं विष्णुं विलसत्सूत्रशोभितम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे हस्तेन दक्षिणेन यज्ञ अभयप्रदमक्षरम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे य पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकं विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम्
अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे। भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे। सुहदं सर्वभूतानां सर्वलक्षणसम्मुचम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे। चिदचित् सर्वजन्तूनां आधारं वरदं परम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे। शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे। पीताम्बरं धरं विष्णुं बिलसत्सूत्रशोभितम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे। हस्तेन दक्षिणेन यज्ञ अभयप्रदमक्षरम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे। यः पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकं विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मीनारायणं भजे। अपार करुणाम्भोधिं आपद्बान्धवमच्युतम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे। भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे। सुहदं सर्वभूतानां सर्वलक्षणसम्मुचम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे। चिदचित् सर्वजन्तूनां आधारं वरदं परम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे। शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे। पीताम्बरं धरं विष्णुं बिलसत्सूत्रशोभितम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे। हस्तेन दक्षिणेन यज्ञ अभयप्रदमक्षरम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे। यः पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकं विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मीनारायणं भजे। अपार करुणाम्भोधिं आपद्बान्धवमच्युतम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे। भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे। सुहदं सर्वभूतानां सर्वलक्षणसम्मुचम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे। चिदचित् सर्वजन्तूनां आधारं वरदं परम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे। शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे। पीताम्बरं धरं विष्णुं बिलसत्सूत्रशोभितम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे। हस्तेन दक्षिणेन यज्ञ अभयप्रदमक्षरम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे। यः पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकं विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मीनारायणं भजे। अपार करुणाम्भोधिं आपद्बान्धवमच्युतम् अशेष दुःखशान्त्यार्थ
लक्ष्मीनारायणं भजे। भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे। सुहदं सर्वभूतानां सर्वलक्षणसम्मुचम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे। चिदचित् सर्वजन्तूनां आधारं वरदं परम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे। शङ्खचक्रधरं देवं लोकनाथं दयानिधिं अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे। पीताम्बरं धरं विष्णुं विलसत्सूत्रशोभितम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे। हस्तेन दक्षिणेन यज्ञ अभयप्रदमक्षरम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे। य पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकं विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मीनारायणं भजे। अपार करुणाम्भोधिं आपद्बान्धवमच्युतम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे। भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे। सुहदं सर्वभूतानां सर्वलक्षणसम्मुचम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे। चिदचित् सर्वजन्तूनां आधारं वरदं परम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे। शङ्खचक्रधरं देवं लोकनाथं दयानिधिं अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे। पीताम्बरं धरं विष्णुं विलसत्सूत्रशोभितम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे। हस्तेन दक्षिणेन यज्ञ अभयप्रदमक्षरम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे। य पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकं विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मीनारायणं भजे। अपार करुणाम्भोधिं आपद्बान्धवमच्युतम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे। भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे। सुहदं सर्वभूतानां सर्वलक्षणसम्मुचम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे। चिदचित् सर्वजन्तूनां आधारं वरदं परम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे। शङ्खचक्रधरं देवं लोकनाथं दयानिधिं अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे। पीताम्बरं धरं विष्णुं विलसत्सूत्रशोभितम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे। हस्तेन दक्षिणेन यज्ञ अभयप्रदमक्षरम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे। य पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकं विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मीनारायणं भजे। अपार करुणाम्भोधिं आपद्बान्धवमच्युतम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे।
भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे सुहदं सर्वभूतानां सर्वलक्षणसम्मुचम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे चिदचित् सर्वजन्तूनां आधारं वरदं परम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे पीताम्बरं धरं विष्णुं बिलसत्सूत्रशोभितम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे हस्तेन दक्षिणेन यज्ञ अभयप्रदमक्षरम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे य पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकं विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मीनारायणं भजे अपार करुणाम्भोधिं आपद्बान्धवमच्युतम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे सुहदं सर्वभूतानां सर्वलक्षणसम्मुचम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे चिदचित् सर्वजन्तूनां आधारं वरदं परम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे पीताम्बरं धरं विष्णुं बिलसत्सूत्रशोभितम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे हस्तेन दक्षिणेन यज्ञ अभयप्रदमक्षरम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे य पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकं विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मीनारायणं भजे अपार करुणाम्भोधिं आपद्बान्धवमच्युतम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे सुहदं सर्वभूतानां सर्वलक्षणसम्मुचम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे चिदचित् सर्वजन्तूनां आधारं वरदं परम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे पीताम्बरं धरं विष्णुं बिलसत्सूत्रशोभितम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे हस्तेन दक्षिणेन यज्ञ अभयप्रदमक्षरम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे य पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकं विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मीनारायणं भजे अपार करुणाम्भोधिं आपद्बान्धवमच्युतम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे भक्तानां वत्सलं भक्ति
गम्यं सर्वगुणाकरम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे सुहदं सर्वभूतानां सर्वलक्षणसम्मुचम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे पीताम्बरं धरं विष्णुं विलसत्सूत्रशोभितम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे हस्तेन दक्षिणेन यज्ञ अभयप्रदमक्षरम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे य पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकं विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेषजगदाधारं लक्ष्मीनारायणं भजे अपारकरुणाम्भोधिं आपद्बान्धवमच्युतम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे सुहदं सर्वभूतानां सर्वलक्षणसम्मुचम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे पीताम्बरं धरं विष्णुं विलसत्सूत्रशोभितम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे हस्तेन दक्षिणेन यज्ञ अभयप्रदमक्षरम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे य पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकं विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेषजगदाधारं लक्ष्मीनारायणं भजे अपारकरुणाम्भोधिं आपद्बान्धवमच्युतम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे सुहदं सर्वभूतानां सर्वलक्षणसम्मुचम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे पीताम्बरं धरं विष्णुं विलसत्सूत्रशोभितम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे हस्तेन दक्षिणेन यज्ञ अभयप्रदमक्षरम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे य पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकं विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेषजगदाधारं लक्ष्मीनारायणं भजे अपारकरुणाम्भोधिं आपद्बान्धवमच्युतम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम्
अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे सुहदं सर्वभूतानां सर्वलक्षणसम्मुचम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे पीताम्बरं धरं विष्णुं बिलसत्सूत्रशोभितम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे हस्तेन दक्षिणेन यज्ञ अभयप्रदमक्षरम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे य पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकं विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मीनारायणं भजे अपार करुणाम्भोधिं आपद्बान्धवमच्युतम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे सुहदं सर्वभूतानां सर्वलक्षणसम्मुचम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे पीताम्बरं धरं विष्णुं बिलसत्सूत्रशोभितम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे हस्तेन दक्षिणेन यज्ञ अभयप्रदमक्षरम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे य पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकं विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मीनारायणं भजे अपार करुणाम्भोधिं आपद्बान्धवमच्युतम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे सुहदं सर्वभूतानां सर्वलक्षणसम्मुचम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे पीताम्बरं धरं विष्णुं बिलसत्सूत्रशोभितम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे हस्तेन दक्षिणेन यज्ञ अभयप्रदमक्षरम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे य पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकं विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मीनारायणं भजे अपार करुणाम्भोधिं आपद्बान्धवमच्युतम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेष दुःखशान्त्यार्थ
लक्ष्मीनारायणं भजे सुहदं सर्वभूतानां सर्वलक्षणसम्मुचम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे पीताम्बरं धरं विष्णुं बिलसत्सूत्रशोभितम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे हस्तेन दक्षिणेन यज्ञ अभयप्रदमक्षरम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे य पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकं विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मीनारायणं भजे अपार करुणाम्भोधिम् आपद्बान्धवमच्युतम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे सुहदं सर्वभूतानां सर्वलक्षणसम्मुचम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे पीताम्बरं धरं विष्णुं बिलसत्सूत्रशोभितम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे हस्तेन दक्षिणेन यज्ञ अभयप्रदमक्षरम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे य पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकं विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मीनारायणं भजे अपार करुणाम्भोधिम् आपद्बान्धवमच्युतम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे सुहदं सर्वभूतानां सर्वलक्षणसम्मुचम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे पीताम्बरं धरं विष्णुं बिलसत्सूत्रशोभितम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे हस्तेन दक्षिणेन यज्ञ अभयप्रदमक्षरम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे य पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकं विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मीनारायणं भजे अपार करुणाम्भोधिम् आपद्बान्धवमच्युतम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे सुह
सुहदं सर्वभूतानां सर्वलक्षणसम्मुचम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे पीताम्बरं धरं विष्णुं बिलसत्सूत्रशोभितम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे हस्तेन दक्षिणेन यज्ञ अभयप्रदमक्षरम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे य पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकं विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मीनारायणं भजे अपार करुणाम्भोधिम् आपद्बान्धवमच्युतम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे सुहदं सर्वभूतानां सर्वलक्षणसम्मुचम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे पीताम्बरं धरं विष्णुं बिलसत्सूत्रशोभितम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे हस्तेन दक्षिणेन यज्ञ अभयप्रदमक्षरम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे य पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकं विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मीनारायणं भजे अपार करुणाम्भोधिम् आपद्बान्धवमच्युतम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे सुहदं सर्वभूतानां सर्वलक्षणसम्मुचम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे पीताम्बरं धरं विष्णुं बिलसत्सूत्रशोभितम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे हस्तेन दक्षिणेन यज्ञ अभयप्रदमक्षरम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे य पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकं विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मीनारायणं भजे अपार करुणाम्भोधिम् आपद्बान्धवमच्युतम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे सुहदं सर्वभूतानां सर्वल
सर्वलक्षणसम्मुचम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे पीताम्बरं धरं विष्णुं बिलसत्सूत्रशोभितम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे हस्तेन दक्षिणेन यज्ञ अभयप्रदमक्षरम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे य पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकं विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेषजगदाधारं लक्ष्मीनारायणं भजे अपारकरुणाम्भोधिम् आपद्बान्धवमच्युतम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे सुहदं सर्वभूतानां सर्वलक्षणसम्मुचम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे पीताम्बरं धरं विष्णुं बिलसत्सूत्रशोभितम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे हस्तेन दक्षिणेन यज्ञ अभयप्रदमक्षरम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे य पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकं विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेषजगदाधारं लक्ष्मीनारायणं भजे अपारकरुणाम्भोधिम् आपद्बान्धवमच्युतम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे सुहदं सर्वभूतानां सर्वलक्षणसम्मुचम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे पीताम्बरं धरं विष्णुं बिलसत्सूत्रशोभितम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे हस्तेन दक्षिणेन यज्ञ अभयप्रदमक्षरम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे य पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकं विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेषजगदाधारं लक्ष्मीनारायणं भजे अपारकरुणाम्भोधिम् आपद्बान्धवमच्युतम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेषदुःखशान्त्यार्थ लक्ष्मीनारायणं भजे सुहदं सर्वभूतानां सर्वलक्षणसम्मुचम्
अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे पीताम्बरं धरं विष्णुं बिलसत्सूत्रशोभितम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे हस्तेन दक्षिणेन यज्ञ अभयप्रदमक्षरम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे य पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकं विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मीनारायणं भजे अपार करुणाम्भोधिम् आपद्बान्धवमच्युतम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे सुहदं सर्वभूतानां सर्वलक्षणसम्मुचम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे पीताम्बरं धरं विष्णुं बिलसत्सूत्रशोभितम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे हस्तेन दक्षिणेन यज्ञ अभयप्रदमक्षरम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे य पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकं विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मीनारायणं भजे अपार करुणाम्भोधिम् आपद्बान्धवमच्युतम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे सुहदं सर्वभूतानां सर्वलक्षणसम्मुचम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे पीताम्बरं धरं विष्णुं बिलसत्सूत्रशोभितम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे हस्तेन दक्षिणेन यज्ञ अभयप्रदमक्षरम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे य पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकं विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मीनारायणं भजे अपार करुणाम्भोधिम् आपद्बान्धवमच्युतम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे सुहदं सर्वभूतानां सर्वलक्षणसम्मुचम् अशेष दुःखशान्त्यार्थ
लक्ष्मीनारायणं भजे चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे पीताम्बरं धरं विष्णुं विलसत्सूत्रशोभितम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे हस्तेन दक्षिणेन यज्ञ अभयप्रदमक्षरम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे य पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकं विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मीनारायणं भजे अपार करुणाम्भोधिम् आपद्बान्धवमच्युतम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे सुहदं सर्वभूतानां सर्वलक्षणसम्मुचम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे पीताम्बरं धरं विष्णुं विलसत्सूत्रशोभितम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे हस्तेन दक्षिणेन यज्ञ अभयप्रदमक्षरम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे य पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकं विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मीनारायणं भजे अपार करुणाम्भोधिम् आपद्बान्धवमच्युतम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे सुहदं सर्वभूतानां सर्वलक्षणसम्मुचम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे पीताम्बरं धरं विष्णुं विलसत्सूत्रशोभितम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे हस्तेन दक्षिणेन यज्ञ अभयप्रदमक्षरम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे य पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकं विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मीनारायणं भजे अपार करुणाम्भोधिम् आपद्बान्धवमच्युतम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे सुहदं सर्वभूतानां सर्वलक्षणसम्मुचम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे
चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे पीताम्बरं धरं विष्णुं विलसत्सूत्रशोभितम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे हस्तेन दक्षिणेन यज्ञ अभयप्रदमक्षरम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे य पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकं विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मीनारायणं भजे अपार करुणाम्भोधिम् आपद्बान्धवमच्युतम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे सुहदं सर्वभूतानां सर्वलक्षणसम्मुचम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे पीताम्बरं धरं विष्णुं विलसत्सूत्रशोभितम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे हस्तेन दक्षिणेन यज्ञ अभयप्रदमक्षरम् अशेष दुःखशान्त्यार्थ लक्ष्मीनारायणं भजे य पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकं विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति।